माता लक्ष्मी का यह चमत्कारी मंत्र अगर आपने सुनकर सिर्फ एक बार भी पूरे विश्वास से बोल दिया तो आपके भी आंगन में स्वयं लक्ष्मी माता स्वर्ण रथ पर सवार होकर पधारेंगी और ऐसा धन बरसाएंगी कि सारी गरीबी, दरिद्रता और कर्ज का नामो निशान मिट जाएगा भक्तों। क्योंकि जब लक्ष्मी माता किसी भक्त के आंगन में उतरती हैं, तो वहां की हर दीवार, हर कोना, हर धूल का कण भी कुबेर का खजाना बन जाता है। इस दिव्य मंत्र में वह महाशक्ति है जो भाग्य का सोया हुआ सूरज को भी जगा देती है और उस घर को वैभव से भर देती है। भक्तों, अगर आप आर्थिक तंगी, रोजगार में रुकावट, व्यापार में घाटा या पैसों की किल्लत से जूझ रहे हैं, तो यह मंत्र आपके आंगन की मिट्टी को भी सोना बना देगा। भक्तों, बस सच्चे मन से माता लक्ष्मी का ध्यान करते हुए इस मंत्र को 108 बार श्रद्धा से सुने और अपने आंगन को माता लक्ष्मी के स्वागत के लिए तैयार करें। मंत्र की शक्ति इतनी तेज है कि जिस दिन आपने इसे पूरे विश्वास से अपनाया, उसी दिन से आपके जीवन में बरकत की बारिश शुरू हो जाएगी और कोई भी शक्ति आपके घर को समृद्ध होने से रोक नहीं पाएगी। भक्तों, सच्चे मन से पूरा श्रवण करें। सदा सौम्य रूपां शुभां श्री जनन्यं धनं यत् प्रसादात् सुखं च लभामः। करे विश्वलक्ष्मीं किरीटो ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा। सदा सौम्य रूपां शुभां श्री जनन्यं धनं यत् प्रसादात् सुखं च लभामः। करे विश्वलक्ष्मीं किरीटो ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा। सदा सौम्य रूपां शुभां श्री जनन्यं धनं यत् प्रसादात् सुखं च लभामः। करे विश्वलक्ष्मीं किरीटो ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा। सदा सौम्य रूपां शुभां श्री जनन्यं धनं यत् प्रसादात् सुखं च लभामः। करे विश्वलक्ष्मीं किरीटो ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा। सदा सौम्य रूपां शुभां श्री जनन्यं धनं यत् प्रसादात् सुखं च लभामः। करे विश्वलक्ष्मीं किरीटो ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा। सदा सौम्य रूपां शुभां श्री जनन्यं धनं यत् प्रसादात् सुखं च लभामः। करे विश्वलक्ष्मीं किरीटो ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा। सदा सौम्य रूपां शुभां श्री जनन्यं धनं यत् प्रसादात् सुखं च लभामः। करे विश्वलक्ष्मीं किरीटो ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम्। ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा।
सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा
सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा
सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा
सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा
सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा
सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा
सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा
सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा
सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा
सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धनसमृद्धिप्रदायै स्वाहा
सदा सौम्यरूपां शुभां श्रीजनन्यं धनं यत् प्रसादात् सुखं च लभामः करे विश्वलक्ष्मीं किरीटोज्ज्वलां तां नमामि प्रशान्तां समृद्धे प्रदात्रीम् ॐ श्रीं ह्रीं क्लीं महालक्ष्म्यै धन समृद्धि प्रदायै स्वाहा। अगर आप चाहते हैं कि ये कृपा आपके आंगन में स्थायी रूप से बनी रहे तो इस मंत्र को 11 से 108 दिनों तक नियमित रूप से सुनें और बोलें। वीडियो को लाइक करें, ज्यादा से ज्यादा लोगों को शेयर करें और चैनल को सब्सक्राइब करके इस दरबार की घंटी को एक बार जरूर बजाएं। माता लक्ष्मी पर अटूट विश्वास रखें, सही कर्म करते रहें। आपका आंगन हमेशा धन, सुख और समृद्धि से भरा रहेगा भक्तों।